अगर आप प्रतिदिन सच्चे मन से एक माला जाप या श्रवण कर लेते हैं तो आपको जो मिलेगा उसकी आपने कभी कल्पना नहीं की होगी। प्रिय भक्तों, जिस पर भगवान विष्णु की कृपा होती है उसका मुकाबला पूरे ब्रह्मांड में कोई नहीं कर सकता। प्रिय भक्तों, शास्त्रों में भगवान विष्णु को सृष्टि का पालनहार कहा जाता है। कार्तिक मास या गुरुवार का दिन सबसे ज्यादा उत्तम होता है। इस दिन भगवान विष्णु की पूजा करने से भक्तों की सभी मनोकामनाएं पूर्ण होती हैं और वह सदैव अपने जीवन में सफल होते हैं। प्रिय भक्तों, यदि कार्तिक मास में ब्रह्म मुहूर्त में स्नान करके श्री हरि की उपासना या मंत्र का जाप या श्रवण करें तो विशेष फल की प्राप्ति होती है और भगवान विष्णु प्रसन्न होते हैं। भक्तों, यदि आप कार्तिक महीने में या कार्तिक पूर्णिमा पर यदि सच्चे मन से 108 बार भगवान विष्णु के इस मंत्र को श्रवण मात्र कर लेते हैं, हम यकीन के साथ कह सकते हैं भगवान विष्णु आपके हर एक कष्ट को क्षण भर में दूर कर देंगे। प्रिय भक्तों, यदि आप अपने शत्रु से कई दिनों से परेशान चल रहे हो, नाना प्रकार के कष्ट आपको मिल रहे हो, मानसिक यातना, मानसिक पीड़ा, शारीरिक पीड़ा आप झेल रहे हो, प्रिय भक्तों, सच्चे मन से भगवान विष्णु के इस मंत्र का श्रवण पान आप अवश्य करें। एक बात का ध्यान अवश्य रखें, मंत्र को पूरा 108 बार या इससे ज्यादा सुनना है, मतलब इस वीडियो को पूरा सुनना है। सुनते सुनते आप ध्यान मग्न हो जाएंगे। प्रिय भक्तों, यह मंत्र आप अपने दुकान में, अपने घर पर, अपने ऑफिस में या किसी भी स्थान पर श्रवण पान कर सकते हैं। श्री हरि भक्तों से हमारी एक छोटी सी विनती है, वीडियो को दिल से एक लाइक अवश्य करें। सदा कल्याणकारी मंगलमयी वीडियो देखने के लिए हमारे चैनल को सब्सक्राइब अवश्य करें। कमेंट में जय श्री हरि विष्णु लिखकर अपनी उपस्थिति अवश्य दें। मंत्र का श्रवण पान करें। ओम भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि। ओम भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि। ओम भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि। ओम भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि। ओम भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि। ओम भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि। ओम भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि। ओम भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि। ओम भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि। ओम भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि। ओम भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि। ओम भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि। ओम भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि। ओम भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि। ओम भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि। ओम भूरिदा त्वयसि श्रुतः पुरुत्रः
भजस्य रारधसि। ॐ भूरिदा श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। भूरिदा श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ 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 भूरिदा श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। भूरिदा श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ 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 भूरिदा श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। भूरिदा श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ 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 भूरिदा श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। भूरिदा श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। भूरिदा श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ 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 भूरिदा श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। भूरिदा श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि।
भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य
श्रुतः पुरुत्रा शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। ॐ भूरिदा त्वस्य श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि। भूरिदा त्वस्य श्रुतः
रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि ॐ भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि ॐ भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि ॐ भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि ॐ भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि ॐ भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि ॐ भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि ॐ भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि ॐ भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि ॐ भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि ॐ भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि ॐ भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि ॐ भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि ॐ भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि ॐ भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि ॐ भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि ॐ भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि ॐ भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि ॐ भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि ॐ भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि ॐ भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि ॐ भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि ॐ भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि ॐ भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि ॐ भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि ॐ भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि ॐ भूरिदा त्वस्य श्रुतः रुद्रः शूरवृत्रहन् आनो भजस्य रारधसि ॐ भूरिदा त्वस्य
श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रा शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रा शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रा शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रा शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रा शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्व रारिधसि ॐ भूरिदा त्वयसि
श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि भूरिदा त्वस्य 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 श्रुतः पुरुत्रः शूरवृत्रहन् आनो भजस्य रारधसि।